सर्वेभ्यः राम राम राम। काशिकावृत्तिः प्रारभ्यते। ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्था व्युत्पन्नरूपसिद्धिः वृत्तिर्यङ्काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते स्य ग्रन्थकारेण। इदानीं सूत्रकारः स्वरप्रकरणं वर्णयन् इदानीं तत्र उदात्तविधायकं सूत्रम् उदात्तसंज्ञकं सूत्रम् अनुदात्तसंज्ञकं सूत्रं स्वरितसंज्ञकं सूत्रं च व्याख्याय इदानीम् एकश्रुतिविषये वक्ति। एकश्रुतिदूरात् सम्बुद्धौ एकश्रुतिः इति क्वचित् नाम असाधुपाठः उपलभ्यते। एकश्रुतिदूरात् सम्बुद्धौ एकश्रुतिदूरात् सम्बुद्धौ अत्र पदविभागः कथम्? एकश्रुतिः क्षम्यताम् एकश्रुति इति प्रथमाविभक्तौ एकवचनं, दूरात् पञ्चमीविभक्तिः एकवचनं, सम्बुद्धौ सप्तमी एकवचनम्। एकश्रुति इत्यत्र इदं तावत् नपुंसकलिङ्गं क्लीबम्। अतः एका श्रुतिः यस्य तत् वाक्यम् एकश्रुति इत्युक्ते इदं सूत्रं वाक्यं कथं भवेत् इति वर्णयति। अवगतं वा? इदं सूत्रं वर्णानां विषये नास्ति, अपि तु वाक्यसम्बन्धी इदं सूत्रं वाक्यमधिकृत्य वदति। एकश्रुतिदूरात् सम्बुद्धौ इति। एका श्रुतिः यस्य तत् वाक्यम् एकश्रुतिवाक्यं भवति इति। पश्यामः का वृत्तिः अस्य सूत्रस्य इति चेत् त्रैस्वर्ये पदानां प्राप्ते दूरात् सम्बुद्धौ ऐकश्रुत्यं विधीयते। एका श्रुतिः यस्य तदिदम् एकश्रुति। पदानां नाम वाक्ये पदानां त्रैस्वर्यप्रयोगः प्राप्तः। पदानां प्रयोगः त्रैस्वर्येण प्राप्तः। नाम त्रैस्वर्यो नाम उदात्त अनुदात्त स्वरित इति एवं कृत्वा तत्र पदानां त्रैस्वर्ये पदानां प्राप्ते प्रयोगः। दूरात् सम्बुद्धौ किं भवति? ऐकश्रुत्यं भवति। एका श्रुतिः यस्य तदिदं वाक्यम् एकश्रुति इति। एकश्रुतिवाक्यं भवति कदा? दूरात् सम्बुद्धौ इति। इदं तावत् विशेषः अयम् अंशः तावत् विशेषः वर्तते। वाक्यम् एकश्रुति भवति कदा भवति? सम्बुद्धौ भवति। दूरात् सम्बुद्धौ भवति। दूरात् इति तस्य विशेषणं। सम्बुद्धिशब्दस्य कः अर्थः अस्मिन् शास्त्रे? सम्बुद्धिः कुत्रापि अस्य शब्दस्य श्रवणं कृतं वा भवद्भिः? सम्बुद्धिशब्दस्य प्रयोगः एकवचनं सम्बुद्धि। सम्बोधनस्य यदि एकवचनं भवति तस्य सम्बुद्धि इति संज्ञा सञ्चिता अस्ति शास्त्रकारेण। परन्तु एकवचनं सम्बुद्धिः इति संबोधन
एकवचनस्य या संज्ञा वर्तते तस्य अत्र ग्रहणं नास्ति। अत्र सम्बुद्धौ इति शब्दस्य एतत् शास्त्रप्रणीतस्य सम्बुद्धिशब्दस्य अथवा सम्बुद्धि संज्ञायाः ग्रहणं नास्ति। कस्य तर्हि पश्यामः। दूरात् सम्बोधयति येन वाक्येन तत् सम्बोधनं सम्बुद्धिः इति उच्यते। येन वाक्येन दूरात् सम्बोधनं भवति। वाक्यं प्रयुज्य दूरे स्थितं यदि कश्चित् आह्वयति अथवा तम् उद्दिश्य किमपि वदति तत् सम्बोधनवाक्यं यदस्ति तस्य सम्बुद्धिः इति यौगिकः अत्र गृह्यते। अवगतं वा? दूराद् आह्वानं यत्र भवति तत्र इदं प्रयुज्यते। एकं निमिषम्। येन वाक्येन दूरात् सम्बोधनं भवति तत् सम्बुद्धि इति शब्देन उच्यते। अत्र एकवचनं सम्बुद्धि इति तस्य ग्रहणं नास्ति। आचार्य सूत्रकार प्रणीतस्य एकवचनं सम्बुद्धिः सम्बोधनप्रथमायाः एकवचनं यदस्ति तस्य सम्बुद्धि इति संज्ञा विहिता तस्य ग्रहणम् अत्र नास्ति। कथं ज्ञायते? वस्तुतः किमस्ति? लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इत्युक्तम्। एवं वा? अस्मिन् शास्त्रे एकं पदं तावत् लाक्षणिकम्, एकं पदं तावत् प्रतिपदोक्तं। प्रतिपदोक्तं नाम साक्षात् उच्चारितं। यत्र सम्बुद्धिशब्दं सम्बुद्धि इति शब्दस्तावत् साक्षात् उच्चारितं वर्तते, उच्चारितः वर्तते। कुत्र? एकवचनं सम्बुद्धिः इत्यत्र। अस्यैव खलु ग्रहणं कर्तव्यं, तस्य ग्रहणमेव खलु न्याय्यम् इति कश्चित् आक्षिपति। तं वदति इदं न एकवचनं सम्बुद्धि इति तस्य ग्रहणं न कर्तव्यम्, अपि तु अत्र यौगिकस्य लाक्षणिकस्य सम्बोधयन्ति येन वाक्येन तद् वाक्यं सम्बुद्धि इति शब्देन तत्र सम्बुद्धिशब्दस्तावत् लाक्षणिकः ग्राह्यः न तु प्रतिपदोक्तः इति उच्यते। कथम् अयं व्यवहारः, कथं वा इदं ज्ञायते यतत्र लाक्षणिकस्य ग्रहणं कर्तव्यं प्रतिपदोक्तस्य ग्रहणं न कर्तव्यम् इति कथं ज्ञायते इति विषये पतञ्जलिकारः किञ्चित् वदति। दूरात् सम्बोधयति येन वाक्येन तद् वाक्यं सम्बुद्धिः इति वृत्तिकारैर्यदुक्तं तस्य उपरि व्याख्यानं ददाति पतञ्जलिकारः। दूरात् सम्बोधयति इति तत्र अनेन अन्वर्थस्य सम्बुद्धिशब्दस्य सम्बुद्धिग्रहणं न पारिभाषिकस्य इति दर्शयति। दूरात् सम्बोधयति येन वाक्येन तत् सम्बुद्धिः इति व्याख्यानं कुर्वता वृत्तिकारेण किम् उक्तं भवति इति चेत् अन्वर्थस्य सम्बुद्धिशब्दस्य ग्रहणं कर्तव्यम्। अन्वर्थो नाम सम्बोधयन्ति यस्मिन् येन वाक्येन तत् सम्बुद्धिः इति अन्वर्थग्रहणं कृतम्। एकवचनं सम्बुद्धिः इत्यत्र अन्वर्थता नास्ति। एवं वा? तत्रापि सम्बोधनम् अस्ति, परन्तु तत् प्रतिपदोक्तमेव भाति। दूरात् सम्बोधयति येन वाक्येन तत् सम्बुद्धिः इति वदता वृत्तिकारेण अन्वर्थता अस्य अस्ति सम्बुद्धिशब्दस्य। पारिभाषिकस्य एकवचनं सम्बुद्धिः इति शब्दस्य ग्रहणं न कर्तव्यं। कथं ज्ञायते इति चेत् उच्यते पारिभाषिकस्य ग्रहणे हि यदि पारिभाषिकस्य एकवचनं सम्बुद्धिः इति पाणिनिप्रोक्तस्य सम्बुद्धिशब्दस्य ग्रहणं यदि क्रियते तदा दोषः भवति। किं? देवा ब्राह्मणा इति अत्र बहुवचनम् अस्ति। अत्रापि देवा ब्राह्मणा इत्यत्र सम्बुद्धिर्वर्तते, इत्युक्ते दूरादाह्वानमस्ति, परन्तु एकवचनान्तताभावात् एकवचनान्तं नास्ति इति कारणेन अत्र एकश्रुतिः न स्यात्। अवगम्यते वा? ये पॉइंट नहीं समझ आया। देवा ब्राह्मणा
हा देवाः ब्राह्मणाः इति बहुवचनान्तस्य सम्बोधनं क्रियते। अत्र सम्बोधनमस्ति परन्तु एकवचनान्तं नास्ति। देवाः ब्राह्मणाः इति। देवाः ब्राह्मणाः इत्यत्र हे देवाः हे ब्राह्मणाः अत्र सम्बोधनमस्ति इत्युक्ते दूरात् आह्वानम् अस्ति, परन्तु सम्बुद्धि इति शब्दस्य नाम अत्र संज्ञा नास्ति। कुतः? एकवचनं सम्बुद्धिः इति सूत्रकारेण उक्तम्। यदि एकवचनं तदा सम्बुद्धिसंज्ञा स्यात्, परन्तु अत्र सम्बोधनमस्ति, सम्बुद्धिसंज्ञा नास्ति इति कारणेन अत्र ऐकश्रुत्यं न स्यात्, अव्याप्तिं दर्शयति। यदि पारिभाषिकस्य ग्रहणं क्रियते तर्हि अत्र न स्यात् इति एकः दोषः। अपि च पारिभाषिकस्य ग्रहणं न कर्तव्यम्, अन्वर्थस्य ग्रहणं कर्तव्यम् इत्यत्र विनिगमकं किमपि अस्ति वा? नाम तत्र किमपि हिंट किमपि अस्ति वा यत् अत्र पारिभाषिकस्य ग्रहणं न कर्तव्यम्, अपि तु अन्वर्थस्य दूरात् सम्बोधयति येन वाक्येन तत् सम्बुद्धिः इति अथवा सा सम्बुद्धिः इति तत्र अन्वर्थस्य ग्रहणे किं गमकं किमपि कारणमस्ति वा इति चेत् अन्वर्थग्रहणं च अन्वर्थग्रहणम् अनेन कारणेन लभ्यते। कथं? दूरात् इत्यनेन सम्बन्धात् लभ्यते। दूरात् इति शब्दः प्रयुज्यते खलु सूत्रे। एकश्रुति दूरात् सम्बुद्धौ इत्यत्र दूरात् इति पदं किं ज्ञापयति अथवा किं वा तत्र विनिगमयति इति चेत् अत्र सम्बुद्धिशब्दः तावत् अन्वर्थः गृह्यते, न तु पारिभाषिकः। कथम्? अन्वर्थग्रहणं च दूरादित्यनेन सम्बन्धात् लभ्यते, न हि आमन्त्रित एकवचनस्य दूरत्वम् अदूरत्वं वा सम्भवति। सम्बोधनम् इति उच्यते, एवं वा? एकवचनं यदस्ति, आमन्त्रितम् एकवचनं यदस्ति, तत्र सम्बोधनम् अस्ति, परन्तु दूरत्वम् अदूरत्वं वा नास्ति, केवलं सम्बोधनं वर्तते। आम्, एवं वा? आम्। दूरात् इति पदं यदस्ति तद् गमयति किम् इदं सम्बुद्धौ इति पदं यदस्ति तत् पारिभाषिकं न, यतोहि दूरादित्यस्य अन्वयः तस्मिन् न स्यात्। तस्मिन् पदे सम्बुद्धौ इति पदे दूरादिति शब्दस्य अन्वयः न स्यात्। कुतः? यतोहि एकवचनं यद् आमन्त्रितम् अस्ति तत् दूरत्वं वा अदूरत्वं वा किमपि न बोधयति। एवम्, एकं निमिषम्। अतः दूरात् इति पदमहिम्ना अत्र सम्बुद्धिशब्दः तावत् पारिभाषिकः न, अपि तु अन्वर्थः। दूरात् सम्बोधौ सम्बुद्धौ, दूरात् सम्बोधने इत्यर्थः। एवं वा? मुझे ये पॉइंट नहीं समझ में आया, आमंत्रित एक वचनस्य दूरत्वम् अदूरत्वं वा संभवति, मतलब ये हिंदी में एक बार बताएंगे इसका क्या? अभी आमन्त्रितं यदस्ति, आमन्त्रितं नाम सम्बोधनं, बुलाना। न आमन्त्रितम् इत्युक्ते तत्र सम्बोधनं यदस्ति खलु, सम्बोधनं। सम्बोधनविभक्तेः आमन्त्रितम् इति संज्ञा। एवं वा? एकवचनं यदस्ति, सम्बुद्धि एकवचनस्य आमन्त्रितम् इत्यपि संज्ञा अस्ति। सम्बोधनप्रथमायाः यद् एकवचनम् अस्ति तस्य नामद्वयम्, एकं तावत् आमन्त्रितम्, अन्या संज्ञा तावत् सम्बुद्धिः इति। एकवचनं सम्बुद्धिः, तस्य आमन्त्रितम् इत्यपि अस्ति। सूत्रं किम्? सामन्त्रितम्, आमन्त्रितम्, अन्यत् एकवचनं सम्बुद्धि। क्षम्यताम्,
विपरीतं सम्बोधनस्य सम्बोधनप्रथमायाः नामद्वयं सम्बोधनम् इति एकम् अन्यथा आमन्त्रितम् इत्यपरम् आमन्त्रितस्य एकवचनस्य सम्बुद्धिः इति संज्ञा सम्बोधनं नाम प्रथमाविभक्तेः सम्बोधने च इति सूत्रेण सम्बोधने अपि प्रथमाविभक्तेः प्रयोगः भवति तस्य सम्बोधनप्रथमा इति व्यवहारः अस्ति एवं वा संबोधन प्रथमा संबुद्धि है ना। हाँ हाँ संबोधन प्रथमा जो है उसका एक और नाम है आमंत्रितम। अच्छा, तो संबोधन एक वचन द्विवचन बहुवचन तीनों को आमंत्रितम होगा। आमंत्रितम ये संज्ञा है। हाँ। संबोधने या प्रथमा सा आमंत्रितं च भवति सामंत्रितम इति सूत्रम्। सामंत्रितम, हाँ। तस्य अनन्तरम् इदं सूत्रम् एकवचनं सम्बुद्धिः। आमन्त्रितस्य एकवचनस्य सम्बुद्धिः इति संज्ञा अस्ति। तत्र सम्बोधनं विवक्षितं दूरात् सम्बोधनं वा समीपात् सम्बोधनं वा किमपि नोच्यते तत्र। अवगतं वा? आम् आम्। सम्बुद्धिः इति संज्ञाया क्रियते तत्र दूरं समीपम् इति कृत्वा तत्र किमपि विशेषणं न दत्तं केवलं सम्बोधनं यदस्ति यस्य आमन्त्रितम् इति संज्ञा वर्तते तत्र एकवचनस्य सम्बुद्धिः इति संज्ञा वर्तते इति तत्सूत्रम्। एकवचनं सम्बुद्धिः तत्र दूरसामीप्यादीनां विवरणं नास्ति अपेक्षा नास्ति। इदानीम् अस्मिन् सूत्रे किमुच्यते एकश्रुति दूरात् सम्बुद्धौ इति उच्यते। दूरात् इति पदं किं द्योतयति अत्र सम्बोधनं दूरात् न तु समीपात् इति एवं वा? दूरात् सम्बोधनम् इति सम्बुद्धिशब्दस्य यदि एकवचनान्तस्य केवलस्य ग्रहणं क्रियते तर्हि दूरात् इति किमपि तत्र न संगच्छते। दूरात् इति शब्दस्य सम्बन्धः न लभ्यते। अवगतं वा? आम्। तो इधर दूरात यही ऑप्शन होगा, अदूरात का नहीं होगा। हाँ तो दूरात शब्द ये जतला रहा है कि ये जो संबुद्धि शब्द है ये एक वचनम संबुद्धि वाला नहीं है। अच्छा, अगर ये एक वचन संबुद्धि ही होता जो संबोधन प्रथमा में जो एक वचन है जो संबुद्धि इस संज्ञक है इस संज्ञा वाला है इसका अगर ग्रहण होता तो दूराद शब्द का कोई संबंध नहीं बैठता। पर वो तो इस तरह से भी आर्ग्यू कर सकते हैं ना कि वहां पे वो एक वचन जो दूर से जो एक वचन संबुद्धि जो दूर से है वो वाला है यहाँ पे, वो भी तो ऐसे भी तो आर्ग्यू कर सकते थे। हाँ परंतु ये एक दोष भी होता है अव्याप्ति दोष, इसलिए उन्होंने पहले बता दिया कि एक अव्याप्ति दोष भी होगा इसमें। ऐसा तो हो सकता था परंतु ये जो अव्याप्ति दोष भी होगा इसमें। और भी एक कारण बताते हैं, देखिए अव्याप्ति दोष माने? हाँ अव्याप्ति, ये सूत्र करने के बाद भी यहाँ एक श्रुति नहीं हो पा रहा है। देवा ब्राह्मणा इत्यत्र इदं सूत्रं न प्रवर्तते, एक श्रुतिः अत्र न प्राप्नोति। यदि संबुद्धि शब्दस्य एकवचनं संबुद्धि इति ग्रहणं क्रियते तदा अत्र बहुवचनान्तस्य संबुद्धि संज्ञायाः अभावात् ये जो देवा ब्राह्मणा है ये संबुद्धि संज्ञक नहीं है। यद्यपि ये आमंत्रित है संबोधन है परंतु ये संबुद्धि ये संज्ञा वाला तो नहीं है ना। अभी हम यदि संबुद्धि शब्द का अन्वर्थ रूप ग्रहण करेंगे संबोधनम संबुद्धिः इति अयमर्थः यदि स्वीक्रियते तदा दूरात् इति अपादानस्य विशेषण संभवः सम्यक् भवति संबोधनस्य क्रियारूपत्वात्। एवं वा? संबोधनं यदस्ति तत् क्रियारूपं वर्तते, क्रियारूपत्वात् अपादानतया दूरात् इति विशेषण संभवात्।
यदि केवलस्य पारिभाषिकस्य सम्बुद्धिशब्दस्य ग्रहणं क्रियते तर्हि दूरत्वम् अदूरत्वं वा तत्र न सम्बध्यते। यदि अन्वर्थस्य सम्बुद्धिशब्दस्य ग्रहणं क्रियते तदा सम्बोधनं यदस्ति, आह्वानं यदस्ति तत् क्रियारूपमस्ति इति कारणेन क्रियारूपत्वात् अपादानतया दूरात् इति विशेषणं सम्भवति तस्य। दूरात् सम्बोधनम् इत्यस्मिन् अर्थे दूरात् सम्बुद्धिः इति। अभी ये जो तीसरा जो पॉइंट है इसमें उन्होंने कहा कि अगर ये पारिभाषिक होता, जैसे एकवचनम संबुद्धि ही, ये हमने संज्ञाकरण कर दिया उसको, कि संज्ञा शब्द का स्वीकार ले लिया। जो एक वचन है, जो एक वचन जो दूर से है, ऐसा हो सकता है क्या? दूर से एक वचन, ये तो होगा नहीं। दूर से बुलाना, ये तो हो सकता है। दूर से आह्वान करना, ये तो संभव हो सकता है। परंतु जो एक वचन है, एक वचनम, उसका दूरत्व से कोई लेना देना नहीं है। ये जो दूर शब्द है, हाँ, जो दूरी को बता रहा है, वो संज्ञा के साथ कैसे संबद्ध होगा? है कि नहीं? अतः दूरत्वम अदूरत्वम यदस्ति तत् क्रियया नाम संबद्धुं शक्यते। संबोधनस्य क्रियारूपत्वात् यदि अन्वर्थरूपस्य सम्बुद्धिशब्दस्य ग्रहणं क्रियते तदा सम्बुद्धिशब्दस्य का अर्थः संबोधनम् इत्यर्थः। संबोधनम् इति यदि क्रियारूपस्य अर्थस्य ग्रहणं क्रियते तदा अपादानरूपतया दूरात् इति शब्दस्य विशेषणत्वं सम्भवति। दूरात् आह्वानं करोति, दूरात् सम्बोधयति इति। अवगतम्? एक्चुअली वो दूर सा मुझे वो ये रीजनिंग समझ नहीं आई कि मतलब अगर एक बार हिंदी या इंग्लिश में एक बार बोलेंगे तो। हाँ, अब मैं बताऊंगा। जो एक वचन है, एक वचन को हमने संबुद्धि ये नाम दे दिया। हाँ जी, वो मैंने मतलब वो सूत्र है 2, 3, 48 और 49। तो सामंत्रितम से आमंत्रित संज्ञा भी हो जाती है संबोधन की, और एक वचन यदि संबोधन हो तो एक वचन संबुद्धि, उसका अगले सूत्र से एक वचन संबुद्धि। ये जो संज्ञा है, ये जो संज्ञा है, हाँ, ये जो संज्ञा है, जो संबुद्धि शब्द है, हाँ, संबुद्धि ये जो शब्द है, इसका दूर शब्द से क्या लेना है? जो दूर वाला संबुद्धि, ऐसे कह सकते हैं क्या? दूर वाली जो नाम, जो दूर वाली जो संज्ञा, ये कह सकते हैं क्या? तो दूर से संज्ञा, ऐसा कोई संभव है क्या? संज्ञा शब्द, संज्ञा जो होती है, हाँ, तो संज्ञा से तो आप कुछ दूरत्व अदूरत्व तो कर नहीं पाएंगे। अगर ये संबुद्धि शब्द का अर्थ ये होता कि बुलाना, संबोधन करना, तो इसमें आप दूर शब्द का अन्वय कर सकते हैं कि दूर से संबोधन करना, निकट से संबोधन करना, ये तो हो सकता है। जो दूर से एक वचन, कह सकते हैं क्या ऐसा वाक्य प्रयोग? दूर से जो एक वचन है, पास से जो एक वचन है, कह सकते हैं क्या? अगर वहां भी आप यही अर्थ लगाएंगे, जो दूर से एक वचनांत को संबोधन करे, तो हो सकता है ना? हाँ, तो अंततो गत्वा आप दूर शब्द का संबोधन इस रूप में इसका विशेषण लगा रहे हैं। वो बुलाने में है, दूरात आह्वानम, दूरात संबोधनम, इस अर्थ में है, न तो एक वचन के साथ है।
दूराद् एकवचनम् इति वक्तुं न शक्यते खलु? दूराद् एकवचने क्या ऐसे नहीं कर सकते हैं? हाँ हाँ हाँ, संबुद्धौ शब्द के जगह पे आप एकवचने कर दें तो दूराद् एकवचने इस शब्द का क्या अर्थ होगा? दूर से जो एकवचन में, क्या अर्थ करेंगे इसका? हाँ, इसका कुछ अर्थ नहीं है एक्चुअली। हाँ, तो संबुद्धौ शब्द का यही अर्थ संगत होगा जब दूर से संबोधन करें। तो संबुद्धि शब्द जो है ये पारिभाषिक नहीं है, अपितु अन्वर्थ है, संबोधनम इस अर्थ में है। ये हमें कैसा पता लगा? दूरात शब्द के होने से। अगर सूत्र में एक श्रुति संबुद्धौ इतना ही होता तो हम पारिभाषिक शब्द का ही ग्रहण करते हैं। संबुद्धौ इत्युक्ते एकवचने एकवचनस्य प्रयोगे, संबुद्धि एकवचनस्य प्रयोगे किं भवति? संबोधने एकवचनस्य प्रयोगे एक श्रुति भवति इति एवं स्यात्। यतः इदानीम् एकश्रुति दूरात् संबुद्धौ इति सूत्रं, तत्र दूरात् इति पदं किं द्योतयति इति चेत् अत्र संबुद्धिशब्दस्य पारिभाषिकस्य ग्रहणं न कर्तव्यम्, अपितु संबोधनम् इत्यस्मिन् अर्थे विद्यमानस्य संबुद्धिशब्दस्य ग्रहणम् अन्वर्थस्य ग्रहणं कर्तव्यम्। तेन दूरात् संबोधनं यत्र भवति अथवा दूरात् संबुद्धौ तत्र एकश्रुति भवति अथवा तदा एकश्रुतिर्भवति। अवगतं वा? संबोधनस्य क्रियारूपत्वात् अपादानतया दूरात् इति विशेषणसम्भवात्। अन्यच्च दूरत्वं कीदृशमस्ति अत्र इति चेत् दूरत्वं च न देशस्वरूपागतमाश्रीयते अनवस्थितत्वात्। अत्र दूरत्वं किं कृतं? दूरत्वं स्थानकृतं वा देशकृतं वा इति चेत् स्थानदेशकृतं नास्ति, अपितु संबोधनक्रियापेक्षया दूरत्वं कीदृशमस्ति इदं? यावति देशे प्राकृतप्रयत्नोच्चारितं सम्बोध्यमानेन न श्रूयते किन्तु अधिकं प्रयत्नम् अपेक्ष्यते तत् संबुद्धौ दूरं भवति। इत्युक्ते यदि एकः पुरुषः निकटे वर्तते, तं सम्बोधयन्ति भवन्तः, तदा तत् दूरत्वं नास्ति। सम्बोधनं यद्यपि अस्ति परन्तु दूरत्वं नास्ति। दूरत्वं नाम किम्? अरे, यद्यपि अयं निकटवर्ती अस्ति परन्तु अन्यापेक्षया दूरत्वं स्यात् खलु। अयं तु पुरुषः मत्समीपे अस्ति परन्तु अन्यमपेक्षया, तत्र यदि मन्यामहे एकस्य पुरुषस्य समीपे तिष्ठति, तस्य मित्रम् अन्यस्मिन् देशे वर्तते, इदानीं दूरत्वं कस्य अपेक्षया वक्तव्यम्? एकः संबोधयति, एकः निकटवर्तिनं पुरुषं संबोधयति, एक व्यक्ति जो है वो पास में है और उनको संबोधन कर रहा है। अब कहने को ये भी हो सकता है कि आपके लिए तो ये पास हो सकता है पर दूसरों के लिए ये दूर होगा जो इसके समीप नहीं है। तो दूरात जो है वो अनवस्थित हो गया ना। देश इस स्वरूप में आप देखें, दूर देश इस अर्थ में देखें तो ये अनवस्थित है। कोई नियम नहीं है कि ये हमेशा ही पास में ही हो, ये दूर में ही हो। तो किसी के लिए ये पास हो सकता है, किसी के लिए ये दूर हो सकता है। तो कोई व्यवस्था नहीं है दूर और समीप का, क्योंकि अवधि नहीं है। तो दूरत्व जो है वो देश स्वरूप से नहीं है। दूरत्वं न देश स्वरूपागतम् आश्रियते किंतु संबोधन क्रियापेक्षया दूरत्वं। संबोधन क्रिया इसकी अपेक्षा से दूर हो। कैसे? जैसे कोई प्राकृत प्रयत्न से यानी सामान्य प्रयत्न से किसी को संबोधन करे और वो सुन नहीं पाए,
जो संबोध्यमान है, जिसको हम संबोधित कर रहे हैं, वो अगर न सुन पाए प्राकृत प्रयत्न से, यानी सामान्य प्रयत्न से जो हम सहज बोलते हैं, उसमें जो संबोध्यमान है, जिसको हम संबोधित कर रहे हैं, वो अगर प्राकृत प्रयत्न से श्रवण कर नहीं सके, तो उनके लिए कुछ अधिक प्रयत्न करके जो हम संबुद्धि करते हैं, उनका जो संबोधन करते हैं, उसको हम यहाँ पर दूर शब्द से कह रहे हैं। दूरम संबुद्ध तत् संबुद्धौ दूरम भवति। अवगतं वा? इत्युक्ते उच्चैः संबोधनं यदा भवति, दूरस्थितं पुरुषं यदि वयम् उच्चैः संबोधयामः तदा इदं भवति। अवगतं वा? इत्युक्ते तत्र त्रैस्वर्येण तत्र वक्तुम् अशक्यत्वात् इदानीं तावत् उच्चैः संबोध्यते, नाम संबोधनं तावत् उच्चैः क्रियते, यतोहि अत्र प्रयत्नाधिक्यं वर्तते, किन्तु अधिकं प्रयत्नम् अपेक्षते इत्युक्तं। प्रयत्नाधिक्ये सति तत्र प्रयत्नस्तावत् उच्चैः शब्दने यापितः, इदानीं तत्र त्रैस्वर्यमपि स्यात् इति वक्तुं न शक्यते, अतः एकश्रुतिर्भवतु इति। उच्चैः यदा दूरस्थितं पुरुषं संबोधयामः तदा एकश्रुत्या संबोधनं कर्तव्यं, न तु तत्र त्रैस्वर्येण इति। इदम् इत्युक्ते इदं सूत्रमिदस्ति, तत् यत् सहजं भवति तत् नाम यत् सहजम् एकश्रुति, नाम एकश्रुति वर्तते वाक्यस्य, तं वर्णयति अथवा तं साधुकरोति। इत्युक्ते उच्चैः शब्दनं यदस्ति तत्र प्रयत्नस्तावत् अधिकः अपेक्षते। उच्चैः शब्दापने जोर से बोलने के लिए आपका बहुत श्रम चला जाता है, और उसमें भी आप उदात्त अनुदात्त स्वरित का भी आप जोड़न करें, तो ये मुश्किल होगा। तो इस कारण जो सहजता से आपको एक श्रुति जो हो जाती है, जो हम दूर से बुलाने के लिए जो हम प्रयत्नाधिक्य से जो ऊंचा स्वर निकालते हैं, उसी में पूरा प्रयत्न उसमें विनियुक्त होने के कारण जो अपने आप जो उदात्त अनुदात्त स्वरितों का श्रवण ना होता है, इस कारण उसको जो एक श्रुति सहज रूप से उत्पन्न होती है, उसको इस सूत्र ने साधु बता दिया है। अवगतं वा? इत्युक्ते बहुत्र किं भवति, अपशब्दस्य प्रयोगः मा भूत् इत्येवमर्थं तत्र सूत्रमपेक्षितम्। एवं वा? आम्। दूसरी जगहों पे जो सूत्रकार करते हैं वो क्या कर रहे हैं, यहाँ गौः शब्द के प्रयोग में गोणी शब्द का प्रयोग ना हो, गोपोतलिका शब्द का प्रयोग ना हो, इसलिए हम साधु शब्दों का निर्वचन करते हैं, अनुशासन करते हैं। इस कारण अपशब्द व्यावृत्तये शास्त्रं प्रणीतम्। एवं वा? अपशब्द व्यावृत्तिः प्रयोजनं शास्त्रस्य। अत्र किम् अस्ति, अत्र सहजतया एकश्रुति साधु अस्ति, लोकस्तावत् एकश्रुत्या एव संबोधनं करोति। जानन् वा अजानन् वा लोकः एकश्रुत्या प्रयोगं करोति यदा दूरात् संबोधयति। इदं यत् संबोधनम् अस्ति तत् साधु इत्येव वदति इदं सूत्रम्। अवगतं वा? जो लोक में जो एक श्रुति जो सहज से आ रहा हो, जैसे दूसरे विषयों में, दूसरे शब्दों के विषय में अपशब्द भी जो प्रयोग बाहुल्य होने के कारण अपशब्दों का प्रयोग हो जाता है, उसको रोकने के लिए शास्त्र का निर्वचन है ना। शास्त्रकार आते हैं कि यहाँ पर साधु शब्द का ही प्रयोग करें, अपशब्द का प्रयोग ना करें, असाधु शब्दों का प्रयोग ना करें। परंतु यहाँ जो है एक श्रुति में जो है ये सहज से
सभी एक श्रुति में ही प्रयोग करते हैं, क्योंकि संबोधन जो होता है वो ऊंचे स्वर से होता है, क्योंकि वहां पर कह दिया कि यहाँ पर प्रयत्न जो है वो थोड़ा सा अधिक मात्रा में चाहिए, अधिकम प्रयत्नम अपेक्षते। यावत् देशे प्राकृत प्रयत्नोच्चारितं संबोध्यमानेन न श्रूयते किंतु प्रयत्नम अधिकम अपेक्षते। जो जिस स्थान पे है वहां पर प्राकृतिक प्रयत्न से यानी सहज प्रयत्न से वो सुन नहीं सके, संबोधन जिसको हम संबोधित कर रहे हैं वो अगर वो सुन नहीं सके, जिसके लिए थोड़ा प्रयत्न ज्यादा अपेक्षित हो, तो वहां दूरम भवति, दूरात् संबोधनम इति उच्यते। तो हमारा पूरा प्रयत्न जो है ऊंचा स्वर निकालने में चला गया, स्वर को थोड़ा सा ऊंचा ऊंचा करने में ही हमारा पूरा प्रयत्न चला गया है, व्यतीत हो चुका है। तो हम उसमें भी उदात्त का और अनुदात्त का सही सही उच्चारण करने में अगर हम प्रयत्न लगाते रहें तो या तो उदात्त आदि सही बैठेंगे या तो हमारा जो प्रयत्न है वो कम हो जाएगा। ऊंचा निकालना, आवाज को जो ऊंचा करना है वो तो चला जाएगा। एवं बा तो लोक में जो एक श्रुति सहज रूप से आ जाता है लोगों में, तो उसको इस सूत्र ने साधु बता दिया है कि हाँ वो ठीक है। जो एक श्रुति लोक में सिद्ध है, जो दूर से जब संबोधन करते हैं लोग अक्सर एक श्रुति में ही प्रयोग करते हैं, उसको हम साधु बताएं, वो साधु है। अवगतं वा? आम्। सर्वं पदमञ्जरी मध्ये अस्ति, दूरात् सम्बोधयति येन वाक्येन इत्युक्त्वा। अस्तु, स्वराणाम् उदात्तादीनाम् अविभागः भेदतिरोधानम् एकश्रुतिः। इदानीम् एकश्रुतिः उच्यते। किं नाम एकश्रुतिः इत्यस्य कः अर्थः इति चेत् स्वराणां नाम उदात्तादीनाम् अविभागः, अविभागः नाम भेदतिरोधानं, भेदस्य उद्भूततया भानं न भवति यत्र। इत्युक्ते उदात्त उदात्तत्वेन, अनुदात्तः अनुदात्तत्वेन, स्वरितः स्वरितत्वेन यत्र न श्रूयते अविभागः भवति, सा एकश्रुतिः इति उच्यते। स्वराणाम् उदात्तादीनाम् अविभागः इत्युक्ते भेदतिरोधानं सा एकश्रुतिः इति एकश्रुतिशब्दस्य निर्वचनं करोति वृत्तिकारः। इदानीम् उदाहरणं पश्यामः। आगच्छ भो माणवक देवदत्त, आगच्छ भो माणवक देवदत्त इत्यत्र इदं तावत् आगच्छ भो इति दूरात् आह्वानं क्रियते, अतः इदं सम्पूर्णं वाक्यं किं भवति, एकश्रुति भवति। अत्र तावत् अयं प्लुतः वर्तते, देवदत्त इति, दूरात् धूते च इति एकं सूत्रं। दूरात् यदा आह्वानं भवति तदा प्लुतः भवति, वाक्यस्य टेः प्लुत उदात्तः इति सूत्रेण तत्र अन्तिमः यः टीसंज्ञकः अस्ति देवदत्त इति अकारः स प्लुतो भवति, अन्यच्च अयम् उदात्तोऽपि भवति एकः। वाक्यं सम्पूर्णं तावत् एकश्रुति भवति। आगच्छ भो माणवक देवदत्त इति रूपम्। अवगतं वा? आम्। अत्र आगच्छ भो माणवक देवदत्त इत्यत्र एकैकस्य शब्दस्य उदात्तादयः स्वराः ये सन्ति ते तिरोहिताः। उदात्तस्य उदात्तत्वेन प्रयोगः नास्ति, अनुदात्तस्य अनुदात्तत्वेन प्रयोगः नास्ति, स्वरितः स्वरितत्वं न लभते, अतः तेषां भेदानां तिरोधानं क्रियते। आगच्छ भो माणवक देवदत्त इति दूरात् नास्ति, दूरात् इति नास्ति। दूरात् इति किम्? आगच्छ भो माणवक देवदत्त इति भवति। अत्र दूराद्धूते च इति सूत्रेण अत्र पृथकरणमपि नास्ति,
इति एकः माणवकः देवदत्तसंज्ञकः अस्ति अत्रैव समीपे, दूरादाह्वानं किमपि नास्ति, अतः तत्र त्रैस्वर्येणैव सम्बोधनं भवति। तत्र दूरात् इति नास्ति, अतः अत्र त्रैस्वर्यं भवति। त्रैस्वर्यं कथं स्यात्? आगच्छ इत्यत्र कः स्वरः इति चेत् आगच्छ इत्यत्र आ इति आङ् अस्ति, स आङ् उपसर्गश्चाभिवर्जम् इति फिट्सूत्रेण अत्र फिट्सूत्रं, तेन आ इति उदात्तः इति आद्युदात्तः। गच्छ गच्छ इति कस्य धातोः किं रूपम्? गमृगतौ इति धातोः किं रूपमिदं? कोऽयं लकारः? मध्यम पुरुष लोट लकार। लोट् लकारः मध्यमपुरुषः एकवचनम्, एवं वा? हाँ। इदानीं तिङन्तमिदं गच्छ इति तिङन्तम्, आ इति अतिङन्तम्, एवं वा? आ इति अतिङ्, गच्छ इति तिङ्, एवं वा? तत्र अष्टाध्यायी मध्ये अष्टमाध्यायस्य प्रथमपादस्य इदं सूत्रं तिङतिङः इति सूत्रं, तिङतिङः इति एकं सूत्रं। तत्र तिङ् किं भवति? अनुदात्तं भवति। तत्र सूत्रं पश्यन्तु कृपया, अष्टाध्यायीम् उद्घाटयन्तु। तत्र अष्टमाध्यायस्य प्रथमपादस्य इदं सूत्रं तिङतिङः इति सूत्रं पश्यन्तु। लब्धं वा? तिङतिङः 8.1 मध्ये अस्ति। लब्धं वा? आं महोदय। 28। हाँ, तत्रैव आदौ अस्ति, बहु दूरं नास्ति, आदौ एव अस्ति। तत्र अनुदात्तं सर्वम् अपादादौ इति सूत्रम् अनुवर्तते। अनुदात्तं सर्वम् अपादादौ इति सूत्रम् अनुवर्तते। अस्ति वा तथा? किञ्चित् उपरि पश्यन्तु। तत्र अनुदात्तं सर्वम् अपादादौ तस्य अनुवृत्तिर्वर्तते, सूत्रस्य अनुवृत्तिः अत्र वर्तते। अत्र तिङ् इति का विभक्तिः? तिङ् प्रथमा, एवं वा? तिङ् अनुदात्तं भवति, तिङ् सर्वम् अनुदात्तं भवति, अनुदात्तं सर्वं, तिङ् सर्वम् अनुदात्तं भवति। कदा भवति? अतिङः। अतिङः इति का विभक्तिः? पंचमी। तिङन्तं यदस्ति तत् सर्वम् अनुदात्तं भवति। सर्वानुदात्तस्य निघातः इति संज्ञा, व्यवहारः, वैयाकरणानां व्यवहारः। यदा सम्पूर्णं पदम् अनुदात्तं भवति तस्य निघातः इति व्यवहारः। सूत्रकारस्य इयं संज्ञा नास्ति, परन्तु वैदिकानां मध्ये अयं व्यवहारः अस्ति, शब्दस्य व्यवहारः। सर्वानुदात्तस्य निघातः इति व्यवहारः वर्तते। इत्युक्ते तिङन्तं सर्वम् अनुदात्तं भवति अथवा तिङन्तस्य निघातः भवति कदा? अतिङः उत्तरस्य। अत्र आ इति अस्ति खलु, आगच्छ इत्यत्र आङ्, आङ् यदस्ति तत् अतिङ् अस्ति, तस्मात् परस्य तिङन्तस्य किं भवति? सर्वानुदात्तता भवति। अवगतं वा? इत्युक्ते गु छु इति उभौ अपि स्वरौ अनुदात्तो भवतः। अवगतं वा? अनन्तरं परं तत्र किमस्ति? आ उदात्तः, गु छ, गकारोत्तर आकारः सः अनुदात्तः, छकारः अपि अनुदात्तः। उदात्तादुत्तरस्य अनुदात्तस्य किं भवति? उदात्त स्वरितपरः, अनुदात्तस्य स्वरितः, स्वरितः स्वरितः। अतः अत्र स्वरितः जातः। अवगतं वा? उत्तरः उत्तरे विद्यमानः अनुदात्तः तथैव तिष्ठति। आगच्छ इति। भो इति पदं, भो इति पदं निपातः, निपातसंज्ञकः, निपातसंज्ञकं पदम्। अतः निपाता आद्युदात्ताः इति
तत्र फिट्सूत्रान्तर्गतं सूत्रं फिट्सूत्रपाठे निपाताः इति सूत्रं तत्र आद्युदात्तः इति अनुवर्तते। एते निपाताः के भवन्ति आद्युदात्ताः भवन्ति। अत्र एकः एव अस्ति अतः स एव आदिः स एव च अन्तिमः इति कृत्वा अयं भो इति पदं तावत् उदात्तः। अवगतं वा? अन्यत् माणवकदेवदत्त इति एतत् पदद्वयम् आमन्त्रितसंज्ञकम् अस्ति सामन्त्रितम् इति सूत्रेण। एवं वा? सम्बोधनम् अस्ति, सम्बोधनस्य आमन्त्रितम् इति संज्ञा अस्ति सामन्त्रितम्, अतः आमन्त्रितस्य च इति सूत्रं तत्रैव अस्ति। पश्यन्तु अष्टाध्यायी मध्ये अष्टमिकस्य प्रथमपादे विद्यमानस्य आमन्त्रितस्य च अष्टमिके विद्यमानमस्ति इदं सूत्रम् आमन्त्रितस्य च। लब्धं वा? तत्र पदात् विद्यमानस्य आमन्त्रितस्य च आमन्त्रितस्य किं भवति? सर्वमनुदात्तं भवति, निघातुः भवति। अवगतं वा? माणवकदेवदत्त इति सर्वमनुदात्तं भवति। अनुदात्ते कृते उदात्तात् परस्य अनुदात्तस्य स्वरितः भवति। ये समझ नहीं आया। आमंत्रितस्य च तो ये कहता है कि पहला अक्षर उदात्त हो जाता है, अनुदात्त हो जाता है। नहीं, आमंत्रित, हाँ सॉरी, उदात्त हो जाता है। आमंत्रित तो ये पूरा संबोधनांत है ना। हाँ, इसका सब कुछ पूरा सर्वम आमंत्रितम यदस्ति आमंत्रितस्य सर्वम अनुदात्तं भवति। माणवक सर्वम अनुदात्तम् एवं भवति। माणवक देवदत्त सर्वम अनुदात्तं भवति। अवगतं वा? नहीं, मुझे समझ नहीं आया, क्योंकि आमंत्रितस्य च जो 61118 है उसके लिए काशिका कहती है आमंत्रितस्य आदर उदात्तो भवति। हाँ, वो यहाँ पर नहीं है। वो आमंत्रित जो है, जो अगर वो आमंत्रित पहला बैठे वाक्य में पहले आए उसको। अच्छा, वो हो दो आमंत्रितस्य च है। हाँ, ये आश्रमिक है। एक अच्छा, ठीक। 8वें अध्याय का पहले पाद में एक सूत्र है आमंत्रित। अच्छा, ठीक है। 8:19 देखना था, मैं गलत वाला देख रहा था। हाँ, तो पदात् उत्तरस्य पदात् अनन्तरम् एकस्य पदस्य अनन्तरं यदा आमन्त्रितं भवति पदात् परस्य आमन्त्रितस्य सर्वम् अनुदात्तं भवति। माणवक देवदत्त इति एवं सर्वम् अनुदात्तं भवति। अनुदात्ते कृते उदात्तात् अनुदात्तस्य स्वरितः, स्वरितस्य अनन्तरं विद्यमानानाम् अनुदात्तानाम् एकश्रुतिर्भवति। स्वरिता संहितायाम् अनुदात्तानाम् इति। अवगतं वा? अरे अत्रापि एकश्रुतिर्भवति खलु, तर्हि कथमिदं प्रत्युदाहरणम्? एते एकश्रुत्या प्रयुज्यन्ते खलु। नकार वकार अकार, न इत्यत्र अकारः, व इत्यत्र अकारः, क इत्यत्र अकारः, देवदत्त इति पदं सर्वम् एकश्रुत्या व्यवह्रियते खलु। अत्रापि एकश्रुतिर्वर्तते खलु। स्वरितात् परस्य अनुदात्तानां स्वरितात् उत्तराणाम् अनुदात्तानाम् एकश्रुतिर्भवति इति उक्त्वा स्वरितात् संहितायाम् अनुदात्तानाम् इति सूत्रेण अत्र एकश्रुतिः विधीयते। एकश्रुतिः यदि अस्ति तर्हि कथं प्रत्युदाहरणं? दूरादिति किम् इति कथम् उच्यते इति चेत् एकश्रुतिवाक्यम् इति सूत्रम्। वाक्यं सम्पूर्णम् एकश्रुतिर्भवति इति उच्यते। एवं वा? एकश्रुति दूरात् सम्बुद्धौ इति सूत्रम्। सूत्रं किं वदति? वाक्यं सम्पूर्णम् एकश्रुतिर्भवति, सम्पूर्णं वाक्यम् एकश्रुति भवति इति उच्यते। यदा दूरात् सम्बोधनं भवति तदा वाक्यमेव एकश्रुति भवति इति उच्यते। अत्र तावत् वाक्यम् अस्ति वा एकश्रुति? एकश्रुति वाक्यमस्ति वा? श्रुति वाक्यं नास्ति। वाक्यं नास्ति, अतः प्रत्युदाहरणं। तस्मिन् अंशे प्रत्युदाहरणं। वाक्ये त्रैस्वर्यम् अस्ति। अत्र उदात्तः श्रूयते, स्वरितः श्रूयते, अनुदात्तः श्रूयते। नानाश्रुतिवाक्यमस्ति।
वाक्यं नानाश्रुति, वाक्यम् एकश्रुति नास्ति। भवतु अत्र एकं पदम् एकश्रुति वर्तते। एकं पदं यदस्ति देवदत्त इति पदं तद् एकश्रुत्या प्रयुज्यते भवतु, परन्तु सूत्रं किमुच्यते? सूत्रं किं वदति? सम्पूर्णं वाक्यमेव एकश्रुति भवति इति। वाक्यस्य एकश्रुतिर्भवति इति उच्यते, परन्तु अत्र वाक्यम् एकश्रुत्या न प्रयुज्यते, केवलं पदमेकं प्रयुज्यते। अतः एकं प्रत्युदाहरणं तिष्ठति। अवगतं वा? तेन एकश्रुतिदूरात् सम्बुद्धौ इति सूत्रं सम्पन्नम्। अग्रिमं सूत्रम् एकश्रुति इति अनुवर्तते। यज्ञकर्मण्यजपन्युङ्खसामसु इति सूत्रम्। यज्ञकर्मणि पदच्छेदः, यज्ञकर्मणि अजपन्युङ्खसामसु, जप न्युङ्ख साम एतेषु वर्जयित्वा यज्ञकर्मणि किं भवति? एकश्रुतिर्भवति। याग में एकश्रुति का प्रयोग करना है, सस्वर पाठ नहीं करना है। कर्म यज्ञकर्मणि तावत् एकश्रुतिर्भवति। वृत्तिं पश्यामः। त्रयस्वर्येण मन्त्राः पठ्यन्ते, तेषां यज्ञक्रियायामपि तथैव प्रयोगे प्राप्ते एकश्रुतिः विधीयते। यज्ञक्रियायां मन्त्राः ये प्रयुज्यन्ते ते त्रैस्वर्येण तेषां प्रयोगे प्राप्ते तेषाम् एकश्रुतिः विधीयते। इत्युक्ते अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विदम् इति यथा पारायणादिषु भवति तथा यज्ञेन भवति। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विदम् होतारं रत्नधातमम् इति कृत्वा तत्र एकश्रुत्या तत्र प्रयोगः कर्तव्यः यज्ञे। तथैव प्रयोगे प्राप्ते एकश्रुति विधीयते। अस्तु, जप न्यूङ्ख सामान्य वर्जयित्वा यज्ञकर्मणि मन्त्राणाम् ऐकश्रुत्यं भवति इति सूत्रार्थः। जप न्यूङ्ख साम एतेषु स्थानेषु सस्वरं भवति प्रयोगः, मन्त्राणां प्रयोगः सस्वरं भवति। तान् वर्जयित्वा एतानि वर्जयित्वा यज्ञकर्मणि मन्त्राणाम् ऐकश्रुत्यं भवति। उदाहरणम् अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अजम् अपां रेतागं सिजिन्वतों स्योना पृथिवी इति कृत्वा तत्र यज्ञकर्मणि एवं तत्र एकश्रुत्या प्रयोगः भवति। अयं मन्त्रः अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अजम् अपागं रेतागं सिजिन्वति स्योना पृथिविभवान् रक्षरा निवेशनी यच्छा निःशर्म सप्रथाः इति कृत्वा तत्र मन्त्राः पठ्यन्ते। परन्तु तत्र एकश्रुतिर्भवति यज्ञकर्मणि। अस्य मन्त्रस्य प्रयोगः यदा भवति यज्ञकर्मणि तदा एतेषां स्वराणां प्रयोगः नास्ति, उदात्तादीनां प्रयोगः न भवति, अपि तु तत्र एकश्रुतिर्भवति। यज्ञकर्मणि मन्त्राणाम् अन्ते ओङ्कारः प्रयुज्यते। जिन्वति अनन्तरं स्योना पृथिवी इति द्वितीयं मन्त्रं। द्वितीयमन्त्रस्य आदौ तावत् अथवा पूर्वमन्त्रस्य अन्ते अनन्तरमन्त्रस्य आदौ तावत् ओम् इति शब्दः प्रयुज्यते। जिन्वतोम् इति भवति। यज्ञकर्मणि तथा प्रयोगः अस्ति। मन्त्राणां भागः न क्रियते। एकस्य मन्त्रस्य अनन्तरं द्वितीयः मन्त्रः उच्चार्यते, मध्ये विरामस्थानेषु ओम् शब्दस्य प्रयोगः भवति। अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अजम् अपां रेतागं सिजिन्वतों स्योना पृथिविभवान् रक्षरा निवेशनी इति कृत्वा तत्र एकश्रुत्या प्रयोगः भवति। मन्त्राणां मध्ये विरामः न भवति, अपि तु तत्र ओङ्कारः प्रयुज्यते।
यज्ञकर्मणि मन्त्राणाम् अन्ते ओङ्कारः प्रयुज्यते इति। अग्निर्मूर्धा दिवः ककुत्पथिः पृथिव्या अजम् अपाकं रेताकं सचिन्वतो। पुनः तदेव क्षम्यताम्। मन्त्राणाम् ऐकश्रुत्यञ्च भवति। अच्छा, ओङ्कारः प्रयुज्यते, अनन्तरं तत्र मन्त्राणाम् एकश्रुतिरपि भवति। सम्पूर्णः मन्त्रः तावत् एकश्रुतिर्भवति। अस्तु, प्रत्युदाहरणं किं? यज्ञकर्मणि इति किं? यदि यज्ञकर्म नास्ति, याज्ञिकप्रयोगः नास्ति, केवलं वेदपारायणं क्रियते, स्वाध्यायः क्रियते, तत्र सम्पाठे मा भूत्। यज्ञकर्मणि इति किं? किमर्थं यज्ञकर्मणि इति उच्यते इति चेत्, यदि यज्ञकर्मणि इति नोच्यते तर्हि सर्वत्र एकश्रुतिः स्यात्, एवं वा? इत्युक्ते अजपन्युङ्खसाम इति तत्र प्रतिषेधः क्रियते खलु। जपे त्रैस्वर्यं भवति, न्यूङ्खे त्रैस्वर्यं भवति, सामसु सामनि किं भवति? त्रैस्वर्यं भवति, अथवा सस्वरं भवति। तान् वर्जयित्वा अन्यत्र, इत्युक्ते तत्र पर्युदासप्रतिषेधः क्रियते। पर्युदासेन याज्ञिककर्म ज्ञायते खलु। किमर्थं यज्ञकर्मणि इति उच्यते इति चेत्, यज्ञकर्मणि इति यदि नोच्यते तर्हि तस्य पर्युदासेन संहितापाठे अथवा पारायणादिषु अपि एकश्रुतिः स्यात्। अतः सम्पाठे संहितापाठे तावत् त्रैस्वर्यं यथा स्यात् इत्येवमर्थं यज्ञकर्मणि इति पृथक् उक्तम्। अवगतं वा? आम्। यज्ञकर्मणि इत्यपि उच्यते, अजपन्युङ्खसामसु इत्यपि उच्यते, कुत्र एकश्रुतिर्भवति इत्यपि उच्यते, कुत्र न भवति इत्यपि उच्यते, एवं वा? सूत्रं यज्ञकर्मणि एकश्रुतिर्भवति, जपन्युङ्खसामसु न इत्येवमर्थं तत्र अजपन्युङ्खसामसु इत्यपि उच्यते। किमर्थम् एतत् द्वयं विधिस्थलमपि प्रदर्श्यते, निषेधस्थलमपि प्रदर्श्यते? किमर्थम् एवं? केवलं निषेधस्थलं प्रदर्शयन्तु, अवशिष्टं तावत् सर्वं विधिप्रदेशः, अवशिष्टः प्रदेशः विधिप्रदेशः, तत्र एकश्रुतिर्भवति, तत्र यज्ञकर्म अपि भवति खलु इति चेत् न तथा यदि वयं केवलं विधिप्रदेशस्य उल्लेखः यदि न क्रियते, यज्ञकर्मणि भवति इति नोच्यते, तदा अजपन्युङ्खसामसु इति परिशिष्टेषु स्थलेषु जपन्युङ्खसाम इति एतान् वर्जयित्वा अन्यत्र एकश्रुतिर्भवति इति चेत्, अन्यत्र केवलं यज्ञकर्म नास्ति, अन्यत्र इति शब्देन संहितापाठः, पारायणं, ब्रह्मयज्ञ इत्यादिकं सर्वमस्ति, तत्र सर्वत्र एकश्रुतिः स्यात्। अतः न सर्वत्र एकश्रुतेः इष्टिर्नास्ति, केवलं यत्र यज्ञकर्म भवति तत्रैव निर्दिश्यते। अतः स्थलमपि निर्दिश्यते, निषेधस्थलमपि निर्दिश्यते। सम्पाठे मा भूत्। अजपेष्विति किम्? जपादिषु किमर्थं निषिध्यते इति चेत् उच्यते, मम आग्नेयवच्चो विहवेश्वस्तु इति। जपादिषु यदि एकैकस्य मन्त्रस्य वारं वारम् उच्चारणं क्रियते तदा तत्र सस्वरमेव कर्तव्यम्, त्रैस्वर्यपाठः तत्र कर्तव्यः, तत्र एकश्रुतिः न। अवगतं वा? मतलब कि जब न्यूंख और साम में स्वर होंगे और यज्ञकर्म में अदरवाइज नहीं होंगे। हाँ, आप इसके पीछे का जो लॉजिक है ये आप समझ सकते हैं। जप जो होता है, जप मानसे च, ये धातु है, मानसी क्रिया है। यज्ञ जो है वो मानसिक क्रिया नहीं है, हाँ, है ना? जो आप बहुत से कामों में आप व्यस्त होते हैं, आपको ये मंत्र का पाठ भी करना है, साथ साथ वहां की जो क्रिया है वो भी देखनी है आपको। हाँ, आप अगर अध्वर्यु हैं, आप अगर होता है, तो आपको बहुत से काम भी होंगे वहां पर।
इस लकड़ी को यहाँ पर रखना है, इस समित को यहाँ पर रखना है, कुंड के इस तरफ जाना है, उधर उसके तरफ मुंह करना है, ऐसे ऐसे बहुत से क्रियाओं को करते करते आपको मंत्र बोलना है। हाँ, तो अगर वहां पर सस्वर का ही पाठ करें आप, ऐसा अगर नियम हो जाता तो मंत्रोच्चारण करने वाला पूरा ध्यान सस्वर उच्चारण करने में जाता उसका। हाँ हाँ वो क्रियाओं में अपना मन ठीक ठीक लगा नहीं पाएगा, क्योंकि वो उसका ध्यान हमेशा कहाँ है, अगर यहाँ पर स्वर का व्यत्यास हो जाए तो मंत्र का अर्थ कुछ और हो सकता है। तो मंत्र से आने वाला उस जो मंत्र से हुआ जो दोष है, उच्चारण दोष, स्वरों का जो दोष है, उसका फल क्या होगा। तो इसमें इसमें पूरा उसकी उसका जो ध्यान है वो उसमें चला जाएगा। तो क्रिया में उसका ध्यान रहे। हाँ, और मंत्र से उन्होंने थोड़ी सी राहत दे दी कि आपको यहाँ पर सस्वर करने की जरूरत नहीं है। हाँ, यज्ञ कर्मणि एक श्रुतिर्भवतु। और जप में क्या है, जप तो मानसिक क्रिया है, तो वहां तो आप हिलना डुलना तो करते नहीं है। हाँ, बैठे बैठे आप मंत्र का जाप कर रहे हैं, तो वहां भी आप अगर एक श्रुति करते हैं तो आपका तो उदासीन ही हो गए आप। वहां तो सस्वर का पाठ कर सकता है ना, मंत्रों का अनुसंधान भी तो कर सकता है वो। तो वो अर्थ के साथ जप करे और वो थोड़ा सा ध्यान भी लगाए, उसमें एकाग्र भी हो। त्रैस्वरी का पाठ वहां पर जरूरी कर दिया कि जप में तो आप सस्वर का ही जप करेंगे, एक श्रुति में नहीं करेंगे। और यहां से अगर वो एक श्रुति करते तो हम जप में क्या करते हैं, थोड़ा सा जल्दी बोलने लग जाते हैं, है ना। जपः कथं भवति, किञ्चित् वेगेन उच्चार्यते खलु, वेगेन शब्दानाम् उच्चारणं भवति। श्रीराम जय राम जय जय राम इति वक्तव्यं, श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम, श्रीराम जय राम, एवं कृत्वा तत्र वेगः क्रियते। मनः कुत्र भवति, शीघ्रं समापनीयं, 100 तावत् शीघ्रं समापनीयं, निमेषद्वयेन समापनीयम्, एवं कृत्वा तत्र मनः भवति, एवं वा। जपः भवति तदा अस्माकं गमनं कुत्र भवति, संख्यापूरणं कर्तव्यम् इति। तत्र एकाग्रता तावत् शब्दस्य उपरि, स्वराणाम् उपरि न भवति, स्वरविषये अथवा अर्थविषये न भवति। अतः त्रैस्वर्येण जपः भवतु इत्युक्ते तत्र वेगः मास्तु, किञ्चित् अर्थानुसन्धानपुरस्सरं अवगतं वा। अतः तत्र निषेधः क्रियते। जपविषये वेगः मा भवेत्, वेगेन जपः नैव कार्यः इति तात्पर्यम्। अवगतं वा। अजपेषु मम आग्नेवर्चो विहवेश्वस्तु, एवं कृत्वा तत्र सस्वर नाम त्रैस्वर्येण पाठः जपादिषु कर्तव्यः, यज्ञकर्मणि तावत् एकश्रुतिः साधु भवति, पारायणादिषु ब्रह्मयज्ञादिषु तावत् सस्वरः एव कार्यः इति। जपः नाम किम्, अनुकरणमन्त्रः, स एव मन्त्रः पुनः पुनः अनुक्रियते, एकस्यैव वारं वारम् उच्चारणं भवति, अनुकरणमन्त्रः। उपांशुप्रयोगः भवति, उच्चैः तस्य प्रयोगः न भवति। यतः अत्र अल्पप्रयासः भवति, एकस्यैव मन्त्रस्य पुनरावर्तनं च भवति, अतः सस्वरः एव कार्यः जपः। उपांशु नाम मतलब लिप्स हिलती हैं जिसमें सर। हाँ, उपांशु इत्युक्ते जोर से नहीं, धीमी आवाज, उसको उपांशु कहते हैं, जिससे केवल जो उच्चारण करने वाला है वो सुन सके, उतनी आवाज, उसको उपांशु कहते हैं। अस्तु,
अजपेषु इति किं मम आग्ने वर्चो विहवेष्वस्तु इति प्रयोगः तत्र सस्वरः कर्तव्यः। अस्तु अग्रे न्यूङ्ख इति किं? न्यूङ्खाः ओकाराः ते कति सन्ति? 16 सन्ति। 16 ओङ्काराणां न्यूङ्ख इति न्यूङ्खाः इति प्रयोगः। तेषु केचित् उदात्ताः केचित् अनुदात्ताः सन्ति। एते तावत् न्यूङ्खाः वेदेषु उपयुज्यन्ते, यज्ञकर्मणि उपयुज्यते। यज्ञकर्मणि केचन ओङ्काराः तादृशाः सन्ति ये उदात्ताः सन्ति, तेष्वेव केचन अनुदात्ताः सन्ति। एते ओकाराः न मकारान्ताः, ओ इति उच्यते। तेषु प्रथम सप्तम त्रयोदशाः त्रयः उदात्ताः। कति मात्राः तेषाम् इति चेत् त्रिमात्राः ते त्रिमात्राः ओकाराः। तेषु 16 ओकाराः सन्ति, तेषु प्रथम सप्तम त्रयोदशाः ओकाराः ते उदात्ताः सन्ति। इतरे 13 षोडशसु 13 अनुदात्ताः। ते अपि प्लुताः सन्ति वा इति चेत् ते प्लुताः न, अपि तु अर्धोकाराः, अर्ध ओकाराः, अर्धोकाराः। वस्तुतः अर्धोकारो नाम ओ इति। कन्नडभाषायां तथा अस्ति। ओ ओ औ इति प्रयोगः वर्तते। वर्णमालायां कन्नडभाषायां तत्र ओ इति एकमात्रा एकमात्राकार अथवा ह्रस्वः ओकारः वर्तते। दीर्घः एकः ओकारः ओ इति, अन्यः एकः ओकारः सः एकमात्राकारकः। तमिळ् भाषायामपि तथा स्यात् इति मन्ये। तादृशः एकः ओकारः वर्तते, यः अनुदात्तः वर्तते, अपि च सः अर्धोकारः सः। ते तथैव उपयुज्यन्ते। तेषां यः स्वरः अस्ति स्वरेण सह ते प्रयुज्यन्ते। न्यूङ्खानां प्रयोगः तथा भवति। एतच्च आश्वलायनेन चतुर्थे अहनि इत्यस्मिन् खण्डे लक्षणेन उक्तम्। आश्वलायनस्य लक्षणग्रन्थः कश्चन वर्तते। तत्र चतुर्थे अहनि इत्यस्मिन् खण्डे इदं सर्वं तत्र न्यूङ्खानां विषये तत्र वर्णितं वर्तते। तो आश्वलायन श्रोतसूत्रम् यदि पठ्यते तदा इदं ज्ञायते। आश्वलायन श्रोतसूत्रं तत्र चतुर्थे हनि इत्यस्मिन् खण्डे तत्र न्यूङ्खानां विषये तत्र वर्णितं भवतु। तत्र न्यूङ्खाः तावत् एकश्रुत्या न प्रयुज्यन्ते, अपि तु तेषां यः स्वरः वर्तते तत्स्वरेण तेषां प्रयोगः भवति। न्यूङ्ख साम असामसु इति किम्? ये विश्वं समन्त्रिणं दः इति जैमिनी संहिता वर्तते। तत्र सामानि वाक्यविशेषस्था गीतजः उच्यन्ते। सामानि इति शब्दः तावत् वाक्यविशेषस्था गीतः, या गीता वर्तते ताः गीतजः सामानि इति उच्यन्ते। तत्र एकश्रुतिर्भवति, तत्र एकश्रुतिः, क्षम्यतां, तत्र एकश्रुतिः न भवति असामसु। इत्युक्ते ऋक् इति एकं, नाम तत्र सामवेदः एवं विभक्तः वर्तते। ऋग्वेदः, यजुर्वेदः, सामवेदः इति उच्यते। तत्र सामवेदे ऋक् भागः एकः, तेषामेव गीतजः सन्ति। ऋक् इत्युक्ते मन्त्रभागः, तस्यैव गीतिः अथवा तस्य ऋचः गीतिः वर्तते। सा गीतिः साम इति उच्यते। एकैकस्य मंत्रस्य ऋग्भागस्य गीतिः वर्तते, उसको अलग अलग रूप से इसको गाया जाता है। एक ही मंत्र का गान होता है उसमें। तो जो मंत्र भाग है उसको ऋक् कहते हैं सामवेद में, तो वो सस्वर होता है। साथ साथ उसके जो गान है, जो गीति है उसका, हाँ,
उसके गान में एक श्रुति नहीं होगा, वो सस्वर ही पढ़ा जाएगा यज्ञ में भी। अवगतं वा? यज्ञकर्मणि किं भवति, सामगः यः सामवेदं गाति सः सस्वरं गाति। इन्द्रम् आह्वय अहम् इन्द्रं होष्ये इति वदति अध्वर्युः, सामवेदिनं वदति अध्वर्युः, हे इन्द्रम् आह्वय अहम् इन्द्रम् अविशा जुहोमि इति वदति। सः कथम् आह्वयति इन्द्रं? तत्र सामेन आह्वयति, सामवेदेन आह्वयति, सामवेद ऋचा गानेन च आह्वयति। यदा तत्र गानं भवति तत्र अयं यज्ञकर्म अस्ति इति कारणेन तत्र एकश्रुत्या न वदति, अपि तु सस्वरं वदति। अवगतं वा? यज्ञकर्म में तीन लेख नहीं, एक तो अध्वर्य होता है जो यजुर्वेदी होता है, जो याग के सारी क्रियाओं को देखता है। एक होता है जो ऋग्वेदी होता है, वो मंत्रों का उच्चारण करता है। और तीसरा जो होता है वो सामवेदी होता है, जो देवों को बुलाता है सामगान से। तो जो ऋग्वेदी है वो सामवेदी को प्रचोदित करता है कि आप इंद्र को बुलाएं आपके गान से, तो वो आकर यज्ञ कुंड में उपस्थित हो, मैं उनको आहुति देना चाहता हूँ। तो ये अपना होता जो है वो सामग को, सामवेदी को बोलता है। स्तोता, उसको स्तोता कहते हैं। सामवेदी जो होता है उसको स्तोता कहते हैं, जो स्तुति करता है वो स्तोता। वो जो स्तोता है, जो सामवेदी है, वो जब इंद्र को बुलाने के लिए, आमंत्रण करने के लिए जब वो साम का पाठ करता है, तो केवल ऋक का पाठ नहीं करेगा, वो उसके साथ गान भी करेगा, उसका उस मंत्र का गान भी करेगा। जो ये गान होगा, क्योंकि ये यज्ञ क्रिया में है, तो यज्ञ कर्मणि किम भवति, एक श्रुति। यज्ञ कर्म में तो एक श्रुति कह दिया है। हाँ, तो सामवेदी जो होगा वो एक श्रुति में गाने लगेगा। तो वो करना नहीं चाहिए उसको। तो इस कारण यज्ञ कर्मणि कहने के बाद असामसो कह दिया। सामवेद का जब होगा प्रयोग तब तो एक श्रुति नहीं होगी कदापि। तो सामवेद का जब वो आमंत्रण करने के लिए सामवेद का गान से करेगा, वो गान सस्वर ही करेगा। तो आपको ये पता होना चाहिए कि दूसरी जगहों पे उदात्त, अनुदात्त, स्वरित, ये 3 स्वर होते हैं। सामवेद में 7 स्वर होते हैं। उदात्त अनुदात्त स्वरितः इव तत्र सप्तस्वराणां तत्र प्रयोगः भवति। साप्तस्वर्यं भवति, त्रैस्वर्यं नास्ति, तत्तु तत्र साप्तस्वर्यं। तो सस्वरमेव पठति तत्र, एकश्रुत्या तत्र सामगः न पठति साम। अवगतं वा? सो असामसु अत्र प्लुतिः इत्युक्ते तत्र अयं प्लुतः अस्ति खलु, 3 इति मात्रा प्रदर्श्यते। वस्तुतः अत्र त्रिमात्रा नास्ति, अपि तु बहुमात्रा इत्यस्य द्योतनं 3 इत्यनेन दर्शितम्। अत्र बहुमात्रा वर्तते। सामवेदे तावत् इति कृत्वा तत्र बहूनां मात्राणां प्रयोगः भवति वर्णस्य। ह्रस्वः, दीर्घः, प्लुतः इति अस्माभिः त्रिमात्राकालिकानां संज्ञाकरणं कृतं। सामवेदे तावत् चतुर्मात्राणां, पञ्चमात्राणां, सप्तमात्राणाम् एवं तत्र वर्णाः सन्ति। सप्तमात्रिकाः वर्णाः, पञ्चमात्रिकाः वर्णाः इति कृत्वा अत्र 3 इति यद् अस्ति तत् बहुमात्रोपदर्शकम्, उपलक्षकं भवति। तो सामसो किं भवति, एकश्रुतिः न भवति। ये शब्दः निपाताः आद्युदात्ताः इति अयम् एकारः उदात्तः। विश्वम् इति अस्ति। विश्वम् इत्यत्र वि शब्दः विषधातोः औणादिकः क्विन् प्रत्ययान्तः। नित्यवात् नित्यादिर्नित्यम् इति नियमात् आद्युदात्तः जायते। विश्वम्
अवगतं वा? आम् समन्त्रिणम् इति पदं। समन्त्रिणम् इत्यत्र समञ्च तत् अत्रिणश्च अत्रिणञ्च इति समत्रिणम्। अत्र समासस्य इति सूत्रम्। षष्ठाध्यायस्य प्रथमपादस्य अन्तिमं सूत्रम् समासस्य इति। समासस्य किं भवति? समासस्य यः अन्तिमः वर्णः सः उदात्तसंज्ञको भवति। समासस्य अन्तः उदात्तो भवति। समासान्तः उदात्तः इत्युक्त्वा तेन अन्तोदात्तः अयं नकारः। अवशिष्टानाम् अनुदात्तं पदमेकवर्जम् इति अनुदात्तता। दः समत्रिणं दः। दः इति पदम् अस्ति, तत् वाक्यस्य अन्ते अस्ति। अतः तिङ् अतिङः अतिङन्तादुत्तरस्य तिङन्तस्य निघातः भवति, अनुदात्तः भवति। अवगतं वा? आम् महोदय। एवं च तत्र एषु सामवेदे तावत् एवं सस्वरस्य प्रयोगः भवति, एकश्रुतिप्रयोगः न भवति। एतेन यज्ञकर्मण्यजपन्युङ्खसामसु इति सूत्रं परिसमाप्तम्। अग्रे उच्चैस्तरां वा वषट्कारः। उच्चैस्तरां वा वषट्कारः इदं लघुसूत्रं, बहु दीर्घं नास्ति। उच्चैस्तरां वा इति एतौ तावत् अव्ययौ, वषट्कारः इति एकं पदं, प्रथमाविभक्तौ एकवचनं। का अनुवृत्तिः? यज्ञकर्मणि इति अनुवर्तते। यज्ञकर्मणि वषट्कारः उच्चैस्तरां वा भवति, एकश्रुतिर्वा भवति। यज्ञकर्मणि नाम सामान्येषु यज्ञेषु किं भवति? स्वाहा शब्दस्य प्रयोगः भवति, एवं वा? सामान्यतया यज्ञकर्मणि अग्नये स्वाहा, सोमाय स्वाहा, इन्द्राय स्वाहा इति कृत्वा तत्र स्वाहा शब्दस्य प्रयोगः भवति। यागेषु स्वाहा शब्दस्य प्रयोगः नास्ति, अपि तु तत्र वौषट् शब्दस्य प्रयोगः भवति। स्वाहा शब्दस्य स्थाने वौषट् शब्दस्य प्रयोगः भवति। अयं वौषट् शब्दः तावत् अत्र सूत्रे वषट्कारः इति शब्देन उच्यते। अयं वषट्कारः अथवा वौषट् शब्दः कथं प्रयुज्यते? अथवा उच्चैः तरां वौषट् इति कृत्वा उच्यते, अथवा वौषट् इति एकश्रुतिर्वा भवति। अवगतं वा? उच्चैस्तराम्, उच्चैस्तराम् इत्यत्र कम्पेरिसन् अस्ति। उच्चैस्तरां वा प्रयुज्यते अथवा एकश्रुतिर्वा भवति। वषट् शब्देन अत्र वौषट् शब्दः लक्ष्यते। वौषट् इत्यस्य उच्यताम्। वषट् शब्दे प्रतिध्वनिः अस्ति। वषट् शब्दे वौषट् शब्दः वौषट् इत्यस्य स्वरविधानं। वौषट् शब्दस्य इदं सूत्रं स्वरविधानं भवति। कोऽपि स्पीकर् वषट् शब्दे वौषट् शब्दः गृह्यते, तस्य इदं स्वरविधानम्, इदं सूत्रं स्वरविधानं करोति। अस्तु, वौषट् इत्येव कुतो न कृतः? यद्येवं वौषट् ग्रहणमेव कस्मात् न कृतम्? उच्चैस्तरां वा वौषट्कारः इत्येव किमर्थं न क्रियते? वषट् शब्दः उच्चार्यते, तेन वषट् शब्देन वौषट् ग्रहणं कर्तव्यम् इति व्याख्यानं क्रियते। किमर्थं सूत्रकारः
वौषट् इत्येन उक्तं सूत्रकारेण वौषट् इति शब्दः एव साक्षात् उच्चारितः उच्चैस्तर अम्बा वौषट्कारः इति वौषट् शब्दस्य प्रयोगः कुतो न कृतः इति आक्षेपते वैचित्र्यार्थं विचित्रता वर्तते सूत्रकारस्य विचित्रा हि सूत्रस्य कृतिः पाणिनेः इति इदं ज्ञापनार्थं क्वचित् सूत्रकारः विलक्षणं भवतु सूत्रम् इति कृत्वा विचित्रतां प्रदर्शयितुं क्वचित् एवं करोति वषट् शब्दम् उच्चारयति परन्तु तस्य अभिप्रायः वौषट् शब्देन वर्तते अवगतं वा आं महोदय उदाहरणं पश्यामः सोमस्याग्ने व्रीहि वौषट् इति उच्चैः वक्तव्यं सोमस्याग्ने व्रीहि वौषट् इति उच्चैः अथवा एकश्रुतिः सोमस्याग्ने व्रीहि वौषट् इति एकश्रुत्या वा प्रयोगः कर्तुं शक्यते अथवा सोमस्याग्ने व्रीहि वौषट् इति कृत्वा तत्र उच्चैः तराम् एवं बहुत्र श्रूयते यदि भवन्तः यज्ञे भागं गृह्णन्ति तदा स्वाहाकारः क्वचित् उच्चैः कुर्वन्ति जनाः अथवा अन्तिमः यः स्वाहाकारः भवति चरमः सः किञ्चित् उच्चैः भवति अवगतं वा स्मृतं वा दृष्टं वा क्वचित् उदाहरणार्थम् अष्टोत्तरशतानाम् आहुतिः भवति इति उच्यते एकस्य मन्त्रस्य अष्टोत्तरशतसङ्ख्यया आहुतिः क्रियते 108 टाइम्स आहुतिः भवति तत्र 107 सप्तोत्तरशतानां तावत् एकश्रुत्या वा अथवा मार्दवेन तत्र मन्त्राणां पठनं भवति यः अन्तिमः मन्त्रः भवति अथवा अन्तिमस्वाहाकारः भवति तदु अत्यन्तम् उच्चैः कुर्वन्ति जनाः याज्ञिकाः उदाहरणार्थम् एकः मन्त्रः वर्तते अग्नये स्वाहा इति अष्टोत्तरशतसङ्ख्यया आहुतिं होष्येति सङ्कल्पं कृत्वा सप्तोत्तरशतं तावत् समानं करोति मार्दवेन करोति अग्नये स्वाहा अग्नये स्वाहा अग्नये स्वाहा इति कृत्वा यः अन्तिमः भवति अग्नये स्वाहा इति उच्चैः वदति सः यः अन्तिमः भवति तथा अयं क्रमः कस्मादागतः इति चेत् मुख्यतः यागादागतः यागेषु एवमस्ति मन्त्रभागः तावत् उपांशु भवति एकश्रुतिर्भवति वौषट्कारस्तावत् उच्चैर्भवति सोमस्याग्ने व्रीः वौषट् इति कृत्वा तत्र उच्चैः वदन्ति जनाः तस्य अनुकरणं होमेषु अपि भवति तथा तत्र वौषट् इति शब्दस्तावत् उच्चैस्तरां वा भवति अथवा एकश्रुत्या वा भवति एकश्रुतिर्वा एतेन इदमपि सूत्रं परिसमाप्तम् उच्चैस्तरां वा वषट्कारः अस्तु अत्र कक्षां परिसमापयामः।